श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यः स्वयं। कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यः स्वयं। सहधर्मचरीं शौरेः समन्त्रितजगत्पिताम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम्। वन्दे वैकुण्ठसेनान्यं देवं सूत्रवती सखम् यद्वेत्र शिखरस्वन्दे विश्वमेतद्व्यवस्थितम्। यस्य सारस्वतं स्रोतो वकुलामोदवासितं श्रुतीनां विश्रमायालं शठारिं तमुपास्महे। नाथेन मुनिनाथेन भवेयं नाथवानकं यस्य नैगमिकं तत्त्वं हस्तामलकथां गतं। नमस्यामरविन्दाक्षं नाथभावे व्यवस्थितं शुद्धसत्त्वमयं शौरेः अवतारम् इवापरम्। अनुज्जितक्षमायोगम् अपुण्यजनबाधकम् अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे। विगाहे यामुनं तीर्थं साधु वृन्दावने स्थितं निरस्तज्जिह्वयस्पर्शे यत्र कृष्णकृतादरः। दयानिज्ञं यतीन्द्रस्य देशिकं पूर्णमाश्रये येन विश्वसृजो विष्णोः अपूर्यतमनोरथः। प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रसादयति यत्सूक्तिः स्वाधीनपदिकां श्रुतिम्। उपवीतिमूर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तम् शरणागतसातवाहमीडे शिखया शेखरिणं पतिं यतीनाम्। उपवीतिमूर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तम् शरणागतसातवाहमीडे शिखया शेखरिणं पतिं यतीनाम्। प्रतयन् विपदेषु तीक्ष्णभावं प्रभुरस्मत्परिरक्षणे यतीन्द्रः। अपृथक् प्रतिपन्नयन्मयत्वैः ववृदे पञ्चमिरायुधैर्मुरारेः। शमितोदयशङ्करादिगर्वः स्वबलादुद्धृतयादवप्रकाशः। अवरोपितवान् श्रुतेन पापार्तान् ननु रामावरजः स एष भूयः। अबुः श्रुतसम्भवं श्रुतीनां जरतीनामयथा यथ प्रचारम् विनिवर्तयितुं यतीश्वरोक्तिः विदतेदास्तिरनीतिपञ्चरस्ताः। अमुनातपनातिशायि भूम्ना यतिराजेन निबद्धनायकश्रीः महती गुरुपङ्क्तिहारयष्टिः विबुधानाहृदयङ्गम विभाति। अलूनपक्षस्य यदि क्षमावृतः विभाति वंशे हरितत्वमक्षतम्। यदुद्भवा शुद्धसवृत्तशीतलाः भवन्ति मुक्ता वलिभूषणं भुवः। अनपाय विष्णुपदसंश्रयं भजे कलया कयापि कलयाप्यनुञ्जितम्। अकलङ्कयोगमजडाशयोदितं यतिराजचन्द्रमुपरागदूरगम्। अभिगम्य सम्यगनघा सुमेधसः यतिचक्रवर्तिपदपद्मपत्तनम्। हरिभक्तदास्य रसिका परस्परं क्रयविक्रयार्हदशया समिन्दते। पुरुषातिवादपरिवार पैशुनप्रभृतिप्रभूत पदनीय पङ्किला स्वदते ममाद्य सुभगा सरस्वती यतिराजकीर्तिगतकैर्विशोदिता। अनुकल्पभूतमुरभित्पदं सताम् अजहत्रिवर्गमपवर्गवैभवम् चलचित्तवृत्तिविनिवर्तनौषधम् शरणं यतीन्द्रचरणं वृणीमहे।
श्वसितावधूतपरवादिवैभवाः निगमान्तनीतिजलदे स्थलस्पृशः प्रतिपादयन्ति गतिमापवर्गिकीम् यदि सार्वभौमपदसात्कृताशयाः मूले निविश्य महताम् निगमद्रुमाणाम् मुष्णन् प्रतारकभयम् धृतनैकदण्डः रङ्गेश भक्तजनमानसराजहंसः रामानुजः शरणमस्तु मुनिस्वयं नः सन्मन्त्रविक्षिपति संयमिनां नरेन्द्रः संसारजिह्मगमुखै समुपस्थितं नः विश्वक्ततं विषयलोभविषं निजाभिः गाढानुभावगरुडध्वजभावनाभिः नातः स एष यमिनां नकरश्मिजालैः अन्तर्निलीनमपनीयतमो मदीयम् विज्ञानचित्रमनगं लिखतीव चित्ते याख्यानकेलिरसिकेन कराम्बुजेन उद्गृह्णतीमुपनिषत्सु निगूढमर्थम् चित्ते निवेशयितुमल्पधियां स्वयं नः पश्येम लक्ष्मणमुनेः प्रतिपन्नहस्ताम् उन्निद्रपद्मसुभगामुपदेशमुद्राम् आकर्षणानि निगमान्तसरस्वतीनाम् उच्चाटनानि बहिरन्तरुपप्लवानाम् पथ्यानि घोरभवसञ्ज्वर पीडितानाम् हृद्यानि वान्तिरतिराजमुनेर्वचांसि शीतस्वभावसुभगानुभवशिकावान् दोषावमर्दनियतोन्नतिरोषतीशः तापानुबन्धशमनस्तपनप्रजानाम् रामानुजोजयति संवलितत्रितमाम् जयति सकलविद्यावाहिनी जन्मशैलः जनिपतपरिवृत्ति श्रान्तविश्रान्तिशाकी निखिलकुमतिमाया शर्वरी बालसूर्यः निगमजलधिवेला पूर्णचन्द्रो यतीन्द्रः मुनिबहुमतसारा मुक्तिनिःश्रेणिकेयम् सहृदयहृदयानाम् शाश्वतीदिष्टसिद्धिः शमितदुरितगन्धा संयमीन्द्रस्य सूक्तिः परिचितगहनान प्रस्नुवीतप्रसादम् भवमरुपरिखिन्नस्फीतपानीयसिन्धुः दुरितरहितजिह्वा दुग्धकुल्या सकुल्या श्रुतिनयनसनाभिः क्षोभते लक्ष्मणोक्तिः नरकमथनसेवा स्वादनाडिन् दमानः हरिपदमकरन्दस्यन्दिन संश्रितानाम् अनुगतबहुशाखास्तापमुन्मूलयन्ति शमितदुरितगन्धाः संयमीन्द्रप्रबन्धाः हतकजनमनीषा कल्पनाकल्पवृक्षाः नानाभूतैर्जगति समयैर्नर्मलीलाविदित्सोः अन्त्यं वर्णं प्रतयति विभोरादिमव्यूहभेदे विश्वं त्रातुं विषयनियतं व्यञ्जितानुग्रहः सन् विश्वक्सेनो यतिपतिरभूत् येत्रसारस्त्रिदण्डः लक्ष्यं बुद्धिरसिकरसनालास्य लीला निदानम् शब्दो स्वादं किमपि जगति श्रोत्रं दिव्यौषधं नः लक्ष्यालक्ष्यै सितजलदिवत् भाति तात्पर्यरत्नैः लक्ष्मीकान्तस्फटिकमुकुरो लक्ष्मणार्योपदेशः स्थितिमवधीरयन्त्यतिमनोरथसिद्धिमती यतिपतिसम्प्रदाय धनोपचिता मधुकरमौलिदत्नमददन्तुरदन्तिगठा करटकटाकवाहि गणशीकरशीभरिताम् निरुपडिरङ्गवृत्तिरसिकामभिताण्डवयन् निगमविमर्शकेलिरसिकैर्निर्वृतैर्विधृतः गुणपरिणत्तसूक्तिदृढकोणविघट्टनया रटति दिशामुखेषु यतिराजयशः पटहः इदं प्रथमसम्भवत्कुमतिजालकूलङ्कषाः
मृषामतविषानल ज्वलितजीवजीवातवः शरन्त्यमृतमक्षर यति पुरन्दरस्योक्तयः चिरन्तन सरस्वती चिकुरबन्धसैरन्द्रिकाः सुधाशन सुदुर्ग्रहश्रुतिसमष्टिमुष्टिन्दयः कदाहवमसौगतान् कपटसौगतान् खण्डयन् मुनिर्मनसि लक्ष्मणो मुदमुदञ्जयत्यञ्जसा मुकुन्दगुणमौक्तिकप्रकरशुक्तिभिः सूक्तिभिः कपर्तिमतकर्दमं कपिलकल्पनावागुराम् दुरत्ययमतीत्य तत् द्रुहिणतन्त्रयन्त्रोदरम् कुदृष्टिकुहनामुखे निपततः परब्रह्मणः करग्रहविचक्षणो जयति लक्ष्मणोऽयं मुनिः कणादपरिपाटिभिः कपिलकल्पनानाटकैः कुमारिलघुभाषितैर्गुरुनिबन्धनग्रन्थिभिः तथागतकथाशतैस्तदनुसारि जल्पैरपि प्रतारितमिदं जगत् प्रगुणितं यतीन्द्रोक्तिभिः कथाकलहकौतुकगृहगृहीत कौतस्कुथ प्रथा जलधि सम्प्लवप्रसनकुम्भ सम्भूतयः जयन्ति सुधियो यतिक्षितिबृदन्ति कोपासना प्रभावपरिभक्तिमप्रमितिभारति सम्पदः यतीश्वर सरस्वती सुरभिताशयानां सताम् वहामि चरणाम्बुजं प्रणतिशालिना मौलिना तदन्यमतदुर्मदज्वलितचेतसां वादिनां शिरः सुनिहितं मया पदमदक्षिणं लक्ष्यताम् भजस्व यति भूपतेरनिदमादि दुर्वासना कदत्वपरिवर्तनश्रमनिवर्तनीं वर्तनीं लभस्व हृदयस्वयं रतपदायुधानुग्रह धृतप्रभृतिनिःसृतधुरितदुर्वतिं निर्वृतिम् कुमतिविहितग्रन्थग्रन्थी प्रभूतमतान्तर ग्रहिणमनस पश्यन्त्यल्पां यतीश्वरभारती विकटमुरभित्वक्ष पीठीपरिष्करणोचितः कुलगिरितुलारोहे भावी कियानिव कौस्तुभः स्थविरनिगमस्तोमस्थेयां यतीश्वरभारती कुमतिफणितिक्षोभक्षीभा क्षिपन्तु भजन्तु वा रसपरिमलश्लाघाघोष स्फुटत्पुटभेदनम् लवणवणिजकर्पूरार्गं किमित्याभिवन्नते वहति महिलामाध्यो भेदास्त्रैमुखरैर्मुखैः वरतनुतया वामो भागशिवस्य निवर्तते तदपि परमं तत्त्वं गोपीजनस्य वशं वदं मदनकदनैर्न क्लिक्षन्ते यतीश्वरसंशयाः निगमपतिकच्छाया शाखी निराशमहानिधिः महितविविधच्छात्रश्रेणी मनोरथसारथिः त्रिभुवनतमप्रत्यूषोऽयं त्रिविध्यः शिखामणिः प्रतयति यतीक्ष्माभृत् पारावरीमविपर्ययाम् जडमतिमुधादन्तादन्ती व्यथौषधसिद्धयः प्रमितिनिधयप्रज्ञाशाली प्रपालनयष्ठयः श्रुतिसुरभयशुद्धानन्दविवशुकवारिदाः यमगतिकथाविच्छेदिन्यो यतीश्वरसूक्तयः प्रतिकलमिह प्रत्यतत्त्वावलोकनदीपिकाः यतपरिबृढग्रन्थाश्चिन्तां निरन्तरयन्ति नः अकलुषपरज्ञानौत्सुक्य क्षुधातुरधुर्दशा परिणतफलप्रत्यासीदत्फले ग्रहि सुग्रहाः मुकुन्दाङ्घ्रिश्रद्धा कुमुदवनचन्द्रातपनिभा मुमुक्षामक्षोभ्यां ददति मुनिबृन्दारकगिरः स्वसिद्धान्तत्वान्त स्थिरकुतुकतुर्वादिपरिषत् दिवाभीतप्रेक्षा दिनकरसमुत्थानपरुषा
निराभादा बोधायनपणिति निष्यन्दसुभगा विशुद्धोपन्यास यतिविदुरशारीरिकनयाः अकुण्ठैकल्पन्ते यतिपतिनिबन्धा निजमुखैः अनिद्राणप्रज्ञारस धमनिवेधाय सुधियाम् विकल्पाटोपेन श्रुतिपदमशेषं विघटयन् यदृच्छा निर्दिष्टे यति नृपतिशब्दे विरमति वितण्डाहङ्कुर्वत् प्रतिकथक वेतण्डपृतना यातव्यापार व्यतिमदन संरम्भकलहः प्रतिष्ठातर्काणाम् प्रतिपदमृचाम् धामयजुषाम् परिष्कारसाम्नाम् परिपणमथर्वाङ्गिरसयोः प्रदीपस्तत्त्वानाम् प्रतिकृतिरसौ तापसगिराम् प्रसक्तिम् संविद्धेः प्रदिशति यतीशनपणितिः हतावत्ये हृद्ये हरिचरणपङ्केरुहयुगे निबध्नन्त्यैकान्त्यम् किमपि यति बुभृत्फणितयः शृणासीरस्कन्द द्रोहिणहरहेरम्बहुतभुक् प्रवेशादिक्षुत्र प्रणतिपरिहर प्रतिभुवः यथाभूतस्वार्था यति नृपति सूक्तिर्विजयते सुधासन्दोहाप्ति सुचरितविभक्ति श्रुतिमताम् कथादृप्यत्कौतस्कुत कलह कोलाहलहत त्रिवेदी निर्वेद प्रशमन विनोद प्रणयिनी श्रुतिश्रेणी चूडापद बहुमते लक्ष्मणमते स्वपक्षस्थान् दोषान् वितथमतीरारोपयति यः स्वहस्तेनोक्षिप्तैः सकलु निजगात्रेषु बहुलम् कलिद्भिर्जम्बालैर्गगनतलमालिम्पति जडः निरालोके लोके निरुपति परस्नेहभरितः यतीक्ष्मा वृद्धिपो यदि न किल जाज्वल्यत इह अहङ्कारत्वान्तम् विजहति कथङ्कारमनगाः कुतर्कव्यालौगम् कुमतिमतपातालकुहरम् यतीक्ष्मा वृत्त्वष्टम् मतमिह नवीनम् तदपि किम् ततः प्रागेवान्यद्वद तदपि किम् वर्णनिकषे निशाम्यन्ताम् यद्वा निजमतितिरस्कारविगमात् निरातङ्काष्टङ्कम् प्रमिडकुहदेव प्रभृतयः सुधासारम् श्रीमत्यतिवरभुव श्रोत्रकुहरे निषिञ्चन्ति न्यञ्जिन्नगमगरिमाण पणितयः यदा स्वादाभ्यास रचय महिमोल्लासितधियाम् सदा स्वाद्यम् काले तदमृतमनन्तम् सुमनसाम् यतिक्षो निर्बर्धुर्यतिदमनिदम् भोगजनता क्षीरश्रेणीजुष्टम् तदिह दृढबन्धम् प्रभवति अविद्यारण्यानि कुहरविहरन्मामकमनः प्रमाद्यन्मातङ्ग प्रथमनिगणम् पादयुगणम् सवित्री मुक्तानाम् सकलजगदेन प्रशमनी करीयो विस्तीर्तैरुपचितरसा यामुनमुखैः निरुच्छेदा निम्नेतरमपि समाप्लावयति माम् यदृच्छा विक्षेपात् यतिपतिधया दिव्यतटिनी चिन्ताशेषदुरर्तदन्तुरवच कन्ताशतग्रन्थिलाः सिद्धान्तानसमिन्दते यतिपति ग्रन्थानुसन्धायिनी मुक्ता शुक्तिविशुद्धसिद्धतटिनी चूडालचूडापदः किं कुल्याम् कलयेत कण्डपरशुर्मण्डूकमञ्जूषिकाम् वन्दे तं यमिनाम् दुरन्दरमहम् मानान्धकारद्रुहा पन्थानम् परिपन्थिनाम् निजदृशा वृन्धानमिन्धानया दत्तम् येन दया सुधाम्बुनिधिनाम् पीत्वा विशुद्धम् पयः कालेन करिशैलकृष्णजलदः काङ्क्षादिकम् वर्षति काषायेण गृहीतपीतवसना दण्डैस्त्रिभिर्मण्डिता सा मूर्तिर्मुरमर्दनस्य जयति
त्रय्यन्तसंरक्षिणी यत्प्रख्यापिततीर्थवर्धितधियामभ्यस्यतां यद्गुणान् आसिन्दोरनिदं प्रदेशनियतः कीर्ति प्रजागर्दिनः लिप्से लक्ष्मणयोगिनः पदयुगं रक्षापरागच्छटा रक्षारोपणधन्यसूरिपरिषत् सीमन्तसीमन्तिकम् इक्षापर्यटनक्षणेषु बिभरां चक्रे गलित्किल्बिषां यद्विन्यासमिषेण पत्रमकरीमुद्रां समुद्राम्बरा नानातन्त्रविलोभितेन मनसा निर्णीतदुर्नीतिभिः कष्टं कुत्सिततुष्टिभिर्यतिपते आदेशवैदेशिकैः व्यासोहासपदीकृत परिहृत प्राचेतसश्चेतसः क्लुप्तकेलिशुकः शुकः स च मुधा भादाय भोदाय नः अर्थ्यातिष्ठति मामिकामतिरसा वाजन्मराजन्वती पत्या संयमिनामनेन जगतामत्याहित चेदिना यत्सारस्वततुक्तसागरसुधा सिद्धौषधा स्वादिना प्रस्वापाय नभो भवीति भगवन्माया महायामिनी शुद्धादेशवशं वदीकृतयति क्षोणीशवाणीशथा प्रत्यादिष्टबहिर्गति श्रुतिशिरप्रासादमासीदति दुग्धोदन्वदपत्यसन्निधि सदा सामोद दामोदर श्लक्ष्णालोकनदौललित्यललितोन्मेष मनीषा मम आस्तां नाम यतीन्द्रपद्धतिजुषामाजानशुद्धमतिः तच्छाव्याजविदग्धमुक्तमधुरं सारस्वतं शाश्वतं को वा चक्षुरुदञ्जयेदपि पुरः साठोपतत्कच्छठा शस्त्राशस्त्रिविहारसंवृतरणा स्वादेषु वादेषु नः पर्याप्तं पर्यचैषं कणचरणकथामाक्षपादं शिशिक्षे मीमांसा मांसलात्मा समजनिषीमुहुः साङ्ख्ययोगौ समाख्यम् इत्थं तैस्तैर्यतीन्द्र त्रुटितबहुर्मृषा तन्त्रकान्तारपान्तैः अन्तर्मोहक्षपान्दैरहः किमिह नश्चिन्तनीयं तनीयः गाथा थाथा गथानां गलति गमनिका कापिली क्वापिलीना क्षीणाकाणादवाणी द्रुहिणहरगिरः सौरभं नारभन्ते क्षामा कौमारिलोक्तिर्जगति गुरुमतं गौरवाद्दूरवान्तम् काशङ्खा शङ्करार्तेर्भजति यतिपतौ भद्रवेदीं त्रिवेदीम् गाथा थाथा गथानां गलति गमनिका कापिली क्वापिलीना क्षीणाकाणादवाणी द्रुहिणहरगिरः सौरभं नारभन्ते क्षामा कौमारिलोक्तिर्जगति गुरुमतं गौरवाद्दूरवान्तम् काशङ्खा शङ्करार्तेर्भजति यतिपतौ भद्रवेदीं त्रिवेदीम् विश्वव्यापिन्यगाधे यतिनृपति यश सम्पदे कार्णवेऽस्मिन् श्रद्धा शुद्धावगाहैः शुभमतिभिरसौ वेङ्कटेशोऽभिषिक्तः प्रज्ञादौर्जन्यगज्जत् प्रतिकतकवचस्थूलवातूलवृत्त्या सप्तत्या सारवत्या समतनुत सखां प्रीतिमेधां समेताम् आशामतङ्गजगणान् वेगान् पादेयति क्षितिपृथक्प्रसभं निरुन्दन् कार्यकथाहव कुतूहलिभिः परेषां कर्णे स एष कवितार्किकसिंहनादः उपशमितकुदृष्टिविप्लवानाम् उपनिषदामुपचारदीपिकेयाम् कबलितभगवद्विभूतियुग्मा दिशतु मतिं यतिराजसप्ततिर्नः उपशमितकुदृष्टिविप्लवानाम् उपनिषदामुपचारदीपिकेयाम्
कबलितभगवद्विभूतियुग्मा दिशतु मतिं यतिराजसप्ततिर्नः करतलामलकीकृतसत्पथाः श्रुतिवितंसितसूनृतसूक्तयः दिवसतारकयन्ति संवत्सरान् यति पुरन्दरसप्ततिसादराः करतलामलकीकृतसत्पथाः श्रुतिवितंसितसूनृतसूक्तयः दिवसतारकयन्ति संवत्सरान् यति पुरन्दरसप्ततिसादराः कवितार्किकसिंहाय कल्याणगुणशालिनी श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।